रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवधयानिदे पशुपते हृत्कल्पितं गृह्यताम्। सौवर्णनवरत्नखण्डरचिते प्रात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानाममतायुतं जलं रुचिकरं कर्पूरकण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरायोर्घ्यं व्यजनं च कादर्शकं निर्मलं वीणाभेरिमृदङ्गं काहलाकलागीतं च नृत्यं तथा अङ्गं प्रणतिः स्तुतिर्बहुविधा ह्येत्यतौ समस्तमया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचराः प्राणाः शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदिखलं शम्भो तवाराधनं करचरणकृतं वाक्कायजं कर्मजं वा श्रवणं नयनं जनं वा मानसं वापराधं विहितं वा सर्वमेततौ क्षमस्वस्य जय जय करुणाब्धे श्रीमहादेव शम्भो हर हर महादेव। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवधयानिदे पशुपते हृत्कल्पितं गृह्यताम्। सौवर्णनवरत्नखण्डरचिते प्रात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानाममतायुतं जलं रुचिकरं कर्पूरकण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरायोर्घ्यं व्यजनं च कादर्शकं निर्मलं वीणाभेरिमृदङ्गं काहलाकलागीतं च नृत्यं तथा अङ्गं प्रणतिः स्तुतिर्बहुविधा ह्येत्यतौ समस्तमया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचराः प्राणाः शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदिखलं शम्भो तवाराधनं करचरणकृतं वाक्कायजं कर्मजं वा श्रवणं नयनं जनं वा मानसं वापराधं विहितं वा सर्वमेततौ क्षमस्वस्य जय जय करुणाब्धे श्रीमहादेव शम्भो हर हर महादेव। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा
दीपं देवधयानिदे पशुपते हृत्कल्पितं गृह्यताम् सौवर्णनवरत्नखण्डरचिते प्रात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं स्याकानाममतायुतं जलं रुचिकरं कर्पूरकण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरायोर्घ्यं व्यजनं च कादर्शकं निर्मलं वीणाभेरिमृदङ्गं काहलाकलागीतं च नृत्यं तथा अङ्गं प्रणतिः स्तुतिर्बहुविधा ह्येत्यतौ समस्तमया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहाचराः प्राणाः शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदिखलं शम्भो तवाराधनं करचरणकृतं वाक्कायजं कर्मजं वा श्रवणं नयनं जनं वा मानसं वापराधं विहितमहिविहितं वा सर्वमेततौ क्षमस्वस्य जय जय करुणाब्धे श्रीमहादेव शम्भो हर हर महादेवा।